श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 43వ దశకము తృణావర్త సంహారము. త్వామేకదా గురుమరుత్పురనాథవోఢుం గాఢాధిరూఢగరిమాణమపారయంతి మాతా నిధాయ శయనే కిమిదం బతేతి ధ్యాయంత్యచేష్టత గృహేషు నివిష్టశంకా तावद्विदूरमुपकर्णितघोरघोषव्याजृम्भिपांसुपटली परिपूरिताशः वात्यावपुः किल दैत्यवरस्तृणावर्ताख्यो जहारजनमानसहारिणं त्वाम् उद्दामपांसुतिमिराहतदृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य भृशं रुरोद तावत् स दानववरोऽपि च दीनमूर्तिः भावत्कभारपरिधारणलूनवेगः सङ्कोचमाप तदनुक्षतपांसुघोषे घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णनवशादुपगम्य गेहं क्रन्दत्सुनन्दमुखगोपकुलेषु दीनः त्वां दानवस्त्वखिलमुक्तिकरं मुमुक्षुः त्वय्यप्रमुञ्चति पपात वियत्प्रदेशात् रोदाकुलास्तदनुगोपगणा बहिष्ठः पाषाणपृष्ठभुवि देहमतिस्थविष्ठम् प्रैक्षन्त हन्त निपतन्तममुष्य वक्षसि अक्षीणमेव च भवन्तमलं हसन्तम् ग्रावप्रपातपरिपिष्टगरिष्ठदेहभ्रष्टासु दुष्टदनुजोपरिधृष्टहासम् आघ्नानमम्बुजकरेण भवन्तमेत्य गोपादधुर्गिरिवरादिवनीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दम् नन्दादिगोपपरिरब्धविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तम् भूयोऽपि किन्नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात्सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं दनुजमेव मयि प्रधून्वन् वातोद्भवान् मम गदान् किमु नोऽधुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्थये त्वाम्। श्रीहरये नमः।